उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रम् मृत्युमृत्युं नमाम्यहम् सत्यज्ञानसुखस्वरूपममलम् क्षीराब्धिमध्यस्थितम् योगारूढमदिप्रसन्नवदनम् भूषासहस्रोज्ज्वलम् तृक्षं चक्रपिनाक भयवरम् बिभ्राणमर्कचविं च त्रीभूत फणीन्द्रमिन्दुधवणम् लक्ष्मीन्द्रसिंहं भजे ओ य नमः ॐ महासिंहाय नमः ॐ दिव्यसिंहाय नमः ॐ महाबलाय नमः ॐ मुग्रसिंहाय नमः ॐ महादेवाय नमः ॐ स्तम्भजाय नमः ॐ ॐमुग्रलोचनाय नमः ॐ रौद्राय नमः ॐ सर्वाद्भुताय नमः ॐ श्रीमते नमः ॐ योगानन्दाय नमः ॐ त्रिविक्रमाय नमः ॐ हरे नमः ॐ कोलाहलाय नमः ॐ चक्रिणे नमः ॐ विजयाय नमः ॐ जयवर्धनाय नमः ॐ पञ्चाननाय नमः ॐ परं ब्रह्मणे नमः ॐ मघोराय नमः ॐ घोरविक्रमाय नमः ॐ ज्वलन्मुखाय नमः ॐ महाज्वालाय नमः ॐ ज्वालामालिने नमः ॐ महाप्रभवे नमः ॐ निडिलाक्षाय नमः ॐ सहस्राक्षाय नमः ॐ दुर्निरीक्षाय नमः ॐ प्रतापनाय नमः ॐ महादंष्ट्रायुधाय नमः ॐ प्राज्ञाय नमः ॐ चण्डकोपिने नमः ॐ सदाशिवाय नमः ॐ हिरण्यकशिबुध्वंसिने नमः ॐ दैत्यदानवभञ्जनाय नमः ॐ गुणभद्राय नमः ॐ महाभद्राय नमः ॐ बलभद्राय नमः ॐ सुभद्रगाय नमः ॐ कराळाय नमः ॐ विकराळाय नमः ॐ विगर्ताय नमः ॐ सर्वकर्त्रे नमः ॐ शिंशुमाराय नमः ॐ त्रिलोकात्मने नमः ॐ ईशाय नमः ॐ सर्वेश्वराय नमः ॐ विभवे नमः ॐ भैरवाडम्बराय नमः ॐ दिव्याय नमः ॐ अच्युदाय नमः ॐ कविमाधवाय नमः ॐ मधोक्षजाय नमः ॐ अक्षराय नमः ॐ सर्वाय नमः ॐ वनमालिने नमः ॐ वरप्रदाय नमः ॐ विश्वम्बराय नमः ॐ अद्भुताय नमः ॐ भव्याय नमः ॐ श्रीविष्णवे नमः ॐ पुरुषोत्तमाय नमः ॐ मनखास्त्राय नमः ॐ नखास्त्राय नमः ॐ सूर्यज्योतिषे नमः ॐ सुरेश्वराय नमः ॐ सहस्रबाहवे नमः ॐ सर्वज्ञाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः ॐ वज्रदंष्ट्रिणे नमः ॐ वज्रनखाय नमः ॐ महानन्दाय नमः ॐ परन्दपाय नमः ॐ सर्वयन्द्रैकरूपिणे नमः ॐ सर्वयन्द्रविदारणाय नमः ॐ सर्वतन्त्रात्मगाय नमः ॐ अव्यक्ताय नमः ॐ सुव्यक्ताय नमः ॐ भक्तवत्सलाय नमः ॐ वैशाखशुक्लभूताय नमः ॐ शरणागतवत्सलाय नमः ॐ उदारकीर्तये नमः ॐ पुण्यात्मने नमः ॐ महात्मने नमः ॐ चण्डविक्रमाय नमः ॐ वेदत्रयप्रपूज्याय नमः ॐ भगवते नमः ॐ परमेश्वराय नमः ॐ श्रीवत्साङ्गाय नमः ॐ श्रीनिवासाय नमः ॐ जगद्व्यापिने नमः ॐ जगन्मयाय नमः ॐ जगत्पालाय नमः ॐ जगन्नाथाय नमः ॐ महाकायाय नमः ॐ द्विरूपभृते नमः ॐ परमात्मने नमः ॐ परं ज्योतिषे नमः ॐ निर्गुणाय नमः ॐ नृकेसरिणे नमः ॐ परतत्त्वाय नमः ॐ परं धान्ये नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ श्रीलक्ष्मीनृसिंहाय नमः ॐ सर्वात्मने नमः ॐ धीराय नमः ॐ प्रह्लादपालकाय नमः